हरिः ओं श्री गुरुभ्यो नमः। हरिः ओं। अद शुक्लयजुर्वेदीय काण्वशाः बृहदारण्यक उपनिषत् प्रथमकाण्डं मधुकाण्डं द्वितीयोऽध्यायं ब्रह्मविद्याप्रकरणं प्रथमब्राह्मणम् अजातशत्रुब्राह्मणम्। ओं नमो ब्रह्मादिभ्यो ब्रह्मविद्या संवृताय कर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्री गुरुभ्यो नमः। हरिः ओं। ॐ दृप्तबालागिः हनुजानो गार्ह्यः आसा सहोवाच अजातशत्रुः काश्या ब्रह्मते ब्रवाणि इति। सहोवाच अजातशत्रुः सहस्रम् एतस्यां वाजिदत्मः जनगो जनग इति वै जना धावन्ति इति। सहोवाच गार्ह्यः यः एवाह सह वा आदित्ये पुरुषः एतमेव अहं ब्रह्म उपासयिति। सह वाच अजातशत्रुः मा एतस्मिन् संवदिष्टाः अधिष्ठाः सर्वेषां भूतानां मूर्धा राजा इति। वा अहम् एताम् उपासयिति। सह यः एतमेवम् उपास्ते अधिष्ठाः सर्वेषां भूतानां मूर्धा राजा भवति। सहोवाच गार्ह्यः यः एव असौ चन्द्रे पुरुषः एतमेव अहं ब्रह्म उपासयिति। सहोवाच अजातशत्रुः मा एतस्मिन् संवदिष्टाः बृहन् पाण्ढरवासः सोमो राज इति वा अहमेतम् उपासयिति। सह यः एतमेव उपास्ते अहः सुतः प्रसूदो भवति न अस्य अन्नं क्षीयते। सहोवाच गार्ह्यः यः एव असौ विद्युति पुरुषः एतमेव अहं ब्रह्म उपासयिति। सहोवाच अजातशत्रुः मा एतस्मिन् संवदिष्टाः तेजस्वी इति वा अहमेदम् उपासयिति। सह यः एतमेवम् उपास्ते तेजस्वीः भवति तेजस्विनीः अस्य प्रजा भवति। सहोवाच गार्ह्यः यः एव अयम् आकाशे पुरुषः एतमेव अहं ब्रह्म उपासयिति। सहोवाच अजातशत्रुः मा एतस्मिन् संवदिष्टाः पूर्णम् अप्रवृत्ति इति वा अहम् एतम् उपासयिति। सह यः एतमेव उपास्ते पूर्यते प्रजया पशुभिः न अस्माद् लोकाद् प्रजा उत्वर्तते। सहोवाच गार्ह्यः यः एव अयं वायौ पुरुषः एतमेव अहं ब्रह्म उपासयिति। सहोवाच अजातशत्रुः मा एतस्मिन् संवदिष्टाः इन्द्रः वैकुण्ठः अपराजितः सेना इति वा अहम् एतम् उपासयिति। सह यः एतमेवम् उपास्ते जिष्णुः अपराजिष्णुः भवति अन्यतस्त्याज्यायी। सहोवाच गार्ह्यः यः एव अयम् अग्नौ पुरुषः एतमेव अहं ब्रह्म उपासयिति।
सहोवाच अजातशत्रुः मामायेदस्मिन् संवदिष्टाः विशासहिः इति वा अहम् एतम् उपासयिति सह यः एदमेव उपास्ते विशासहिः हा भवति विशासहिः हा अस्य प्रजा भवति। सहोवाच गार्ह्यः यः एव अयम् अप्सु पुरुषः एदमेव अहं ब्रह्म उपासयिति सहोवाच अजातशत्रुः मामायेदस्मिन् संवदिष्टाः प्रतिरूप इति वा अहमेद उपासयिति सह यः एदमेव उपास्ते प्रतिरूपं ह एव एनम् उपगच्छति न अप्रतिरूपम् अधः प्रतिरूपः अस्माद् जायते। सहोवाच गार्ह्यः यः एव अयम् आदर्शे पुरुषः एदमेव अहं ब्रह्म उपासयिति सहोवाच अजातशत्रुः मामायेदस्मिन् संवदिष्टाः रोजिष्णुः इति वा अहमेदम् उपासयिति सह यः एतमेवम् उपास्ते रोजिष्णुः हा भवति रोजिष्णुः हा अस्य प्रजा भवति अधः यैः सन्निगच्छति सर्वान् तान् अधिरोचते। सहोवाच गार्ह्यः यः एव अयम् इन्दं पश्चाद् शब्दः अनुद्येतेत एवम् अहं ब्रह्म उपासयिति सहोवाच अजातशत्रुः मामायेदस्मिन् संवदिष्टाः असुरिति वा अहम् एतम् उपासयिति सह यः एतमेवम् उपास्ते सर्वं ह एव अस्मिन् लोके आयुरेति न एनं पुराकालाद् प्राणः जहाति। सहोवाच गार्ह्यः यः एव अयम् दिक्षु पुरुषः एदमेव अहं ब्रह्म उपासयिति सहोवाच अजातशत्रुः मामायेदस्मिन् संवदिष्टाः द्वितीयः अनपकः इति वा अहमेदम् उपासयिति सह यः एदमेव उपास्ते द्वितीयवान् हा भवति न अस्माद् गणः छिद्यते। सहोवाच गार्ह्यः यः एव अयम् छायामयः पुरुषः एतमेव अहं ब्रह्म उपासयिति सहोवाच अजातशत्रुः मामायेदस्मिन् संवदिष्टाः मृत्युः इति वा अहमेदम् उपासयिति सह यः एदमेवम् उपास्ते सर्वं ह एव अस्मिन् लोके आयुः इति न एनं पुराकाला मृत्युः आगच्छति। सहोवाच गार्ह्यः यः एव अयम् आत्मनि पुरुषः एदमेव अहं ब्रह्म उपासयिति सहोवाच अजातशत्रुः मामायेदस्मिन् संवदिष्टाः आत्मनि दिवा अहम् एतम् उपासयिति सह यः एदमेव उपास्त आत्मनि हा भवति आत्मनि हा अस्य प्रजा भवति सह तूष्णीम् आस गार्ह्यः। सहोवाच अजातशत्रुः एतावन्नु इति एतावत् हि इति न एतावता द्वितीयं भवति इति सहोवाच गार्ह्यः उपत्वायानि इति। सहोवाच अजातशत्रुः प्रतिलोमं च एतद् यः ब्राह्मणः क्षत्रियम् उपेयाद् ब्रह्ममे वक्ष्यति इति वि एवत्वा न्यपयिष्यामि इति तं पाणौ आदाय उत्तस्थौ तौ पुरुषं सुप्तम् आजग्मधुः तं एतैः नामभिः आमन्त्रायां चक्रे बृहन् पाण्ढरवासः
सोम राजन् इति सः न उत्तस्तौ तं पाणिना आपेक्षं बोधयां चकार सः ह उत्तस्तौ सहोवाच अजातशत्रुः यत्र एषः एतत् सुप्तः अभूत् यः एषः विज्ञानमयः पुरुषः को एषः तदा अभूत् कुतः एतद् आगात् इति तद् ह न मेने गार्ह्यः सहोवाच अजातशत्रुः यत्र एषः एतत् सुप्तः अभूत् यः एषः विज्ञानमयः पुरुषः तद् येषां प्राणानां विज्ञानेन विज्ञानमाधाय यः एषः अन्तर्हृदये आकाशः तस्मिन् च एते तानि यथा गृह्णाति अतः हि एतद् पुरुषः स्वपिति नाम तद्गृहीता एव प्राणः भवति गृहीता वाक् गृहीतं चक्षुः गृहीतं श्रोत्रं गृहीतं मनः सः यत्र एतद् स्वप्नः यया चरति तेह अस्य लोकाः तद् उत एव महाराजः भवति उद एव महाब्राह्मणः उद एव उच्चावचं निगच्छति सः यथा महाराजः जानपदान् गृहीत्वा स्वे जनपदे यथा कामं परिवर्तते एव एषः एतत् प्राणान् गृहीत्वा स्वे शरीरे यथा कामं परिवर्तते अधः यथा सुषुप्तो भवति यथा न कस्यचन वेद हितानामनाढ्यो 270 सहस्राणि ऋतयाद् पुरीतदम् अभिप्रतिष्ठन्ते ताभिः प्रत्यवसृप्य पुरीतदि शेते सः यथा कुमारो वा महाराजो वा महाब्राह्मणो वा अधिग्नीम् आनन्दस्य गत्वा शयिद एवम् एव एषः एदश्येते सः यथोर्ननाभिः तन्दुनाम् उच्चरेद् यथा अग्नेः शुद्रा विस्फुलिङ्गाः विच्चरन्ति एवमेव अस्माद् आत्मनः सर्वे प्राणाः सर्वे लोकाः सर्वे देवाः सर्वाणि भूतानि विच्चरन्ति तस्य उपनिषद् सत्यस्य सत्यमिति प्राणा वै सत्यं तेषामेष सत्यम् ॐ शान्ति शान्ति शान्तिः अथ शुक्ले यजुर्वेदीय काण्वशाः बृहदारण्यक उपनिषत् प्रथमकाण्डं मधुकाण्डं द्वितीय अध्यायं ब्रह्मविद्याप्रकरणं प्रथमब्राह्मणम् अजातशत्रुब्राह्मणं समाप्तम् ॐ नमः परमर्षिभ्यो नमः परमर्षिभ्यो नमः परमर्षिभ्यः।